श्रीप्रज्ञाविवर्धनस्तोत्रमन्त्रस्य सनत्कुमारऋषिः स्वामी कार्तिकेयो देवता अनुष्टुप्छन्दः मम सकलविद्यासिद्ध्यर्थं जपे विनियोगः श्रीस्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोगिनिनन्दनः स्कन्दकुमारसेन स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारीशिखिध्वजः तारकारि उमापुत्रः रोचारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धस्तारस्वतो सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीश पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः अष्टाविंशतिनामानि मदीयानीति यः पठे प्रत्यूषं श्रद्धया युक्तो मूपो वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनं महाप्रज्ञामवाप्नोति नात्रकार्याविचारणा इति श्रीप्रज्ञाविवर्धनस्तोत्रं सम्पूर्णं शुभं भवतु